Govinda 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 श्रीवेङ्कटेशं शरणं प्रपद्ये प्रपद्ये तं गिरिं प्रायः श्रीनिवासानुकम्पयाम् इक्षुषारस्रवं चैव तन्मूर्त्या शर्करायितं समस्तजननीं वन्दे चैतन्यस्तन्यदायिनीं श्रेयसीं श्रीनिवासस्य करुणामिव रूपिणी। अंदर ओकसारि भगवत ध्यानं चेसुकोंडि। अलमेन मंगवरद गोविंदा गो प्राणायाम विधानं तेलिसिन वारैते प्राणायामं चेसुकोंडि। मगवाळ्ळु आडवाळ्ळु मगवाळ्ळं तगुल्ते चालु। तेलियनि वाळ्ळु गालिनि ओक मूडु सार्लु बागा पील्चि वदिलेयंडि। मनसुनु प्रशांतंगा उंचुकोनि సంకల్పం చేసుకోండి। సంకల్ప విధానం ప్రాణాయామం చేసిన తర్వాత సంకల్ప విధానం తెలిసిన వాళ్ళు సంకల్ప విధానంలో కూర్చోండి। మాతో పాటు చెప్పగలిగితే చెప్పండి, లేదా స్మరించుకోండి చాలు। మీ యొక్క తల్లిదండ్రులకు గురువులకు కులదైవానికి ఇష్టదైవానికి అలమేలమంగా సమయతుడైనటువంటి వెంకటేశ్వర స్వామి వారికి ఒకసారి బాగా నమస్కారం చేసుకోండి, ధ్యానం చేసుకోండి। వందే లక్ష్మీపతిం దేవం శంఖచక్ర గదాధరం విద్యామూర్తిం హయగ్రీవం శబ్దార్థ జ్ఞానలబ్ధయే అమృతాత్మాదమేఘావం అమృతాహరణం విభుం పాంచరాత్రాగమాచార్యం వందే వైకుంఠభూపతిం విశ్వక్సేనం దరాదార్క్షం భరద్వాజగం కపింజలం వశిష్ఠాది మునీన్ వందే పాంచరాత్ర ప్రవర్తకాన్ అస్మత్ గురుభ్యో నమః అస్మత్ పరమ గురుభ్యో నమః అస్మత్ సర్వ గురుభ్యో నమః అస్మత్ పరమేష్టి గురుభ్యో నమః గురుభ్యశ్చ తద్ గురుభ్యశ్చ నమో వాకమదీమహే వృణీమహే చ తత్రాద్యో జంపదీ జగదాంపదీ శుక్లాంబరధరం విష్ణు శశివర్ణం దదర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వముక్తోపశాంతయే యస్య ద్విరదవక్త్రాద్యాః పారిషద్యా పరశ్శతం విఘ్నం నిఘ్నంతి సదదం విశ్వక్సేనం తమాశ్రయేత్। గోవింద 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 అస్య శ్రీ భగవతో మహాపురుషస్య విష్ణోరాజ్ఞయ ప్రవర్తమానస్య అద్య బ్రహ్మణః విదీయపరార్థే శ్రీ స్వేదవరాహగల్పే వైవస్వతమన్వంతరే అష్టావింశతమే కలియుగే ప్రథమపాదే జంభోద్వీపే భారతవర్షే భరతఖండే శకాబ్దే మేరోర్దక్షిణదిగ్భాగే కృష్ణాకావేర్యోర్మధ్యదేశే ఆదివరాహక్షేత్రే సువర్ణముఖరీ ఉత్తరదిగ్భాగే పద్మసరోవరీ తీర్థసమీపే శుకపురీ అగ్రహారే అస్మిన్ వర్తమానే వ్యవహారిక చాంద్రమానేన ప్రభవాది షష్ఠి శ్రీ విజయాభ్యుదయ నామ సంవత్సరానామద్దే మంగళకర శోభకృత నామ సంవత్సరే ఉత్తరాయణే శిశిర ఋతు మాఘమాసే శుక్లపక్షే అష్టమ్యాం శుభరిరో వాసరాః స్థిరవాసరయుక్తాయాం కృత్తికా నక్షత్రయుక్తాయాం
श्री विष्णु योग श्री विष्णुकरण शुभ योग शुभकरण एवं गुण विशेषण विशिष्टायां अस्यां शुभदितो अस्य यजमानस्य गोत्रोद्भवस्य अंदरू मी ओक गोत्रमु मी पेरु मी तल्लिदंड्रुल पेर्लु मी पेर्लु मी भार्य पिल्लल पेर्लन्नी कूडा ఒక్కసారి స్మరించుకోండి, సంకల్పం చేసుకోండి. ఎల్లారూ ఉంగ పేరు నక్షత్రం గోత్రం ఇంక ఆత్లే ఇరుక్కిరవా பெரியவா பேரு உங்க பேர் எல்லாமே ஸ்மரண பண்ணிக்கோங்கோ. சொல்ல முடிஞ்சா சொல்லுங்கோ. மம க்ஷேம ஸ்தைரிய தைரிய வீரிய விஜய அபய ஆயுஹு ஆரோக்ய ஐஸ்வர்ய அபிவிருத்தியர்த்தம் தர்ம अर्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थम धन कनक वस्तु वाहन अभिवृद्ध्यर्थम प्राप्तिता लक्ष्मी चिरकाल संरक्षणार्थम अप्राप्तिता लक्ष्मी प्राप्यर्थम श्री महालक्ष्म्याः परिपूर्ण कृपा कटाक्ष सिद्ध्यर्थम विशेषतः मेरु ये कल्याणोत्सव देनिकोसमैते संकल्पिंची चेस्तुन्नारो आ योक्क कोरिकनु ओकसारी स्वामी अम्मवार्लकु विनविंचुकोंडि. निंगे एदनाल इंद कल्याणोत्सव तंड्रिलो अंद संकल्पत ओरुवाडि तायार्कु विज्ञापनं पण्णिकोंगो. जिस कामना के लिए आप ये कल्याणोत्सव कर रही है उस कामना को एक बार स्मरण कीजिए, माताजी को विज्ञापन कीजिए. चपंडि मम मनोभीष्ट फल सिद्ध्यर्थम आध्यात्मिक आदिदैविक आदिभौतिक तापत्रय निवारण अर्थम श्री अलमेल मंगा समेत श्रीनिवास नित्य कल्याण महोत्सवम आचार्य अनेन सहायेन कारयिष्ये. ఒకసారి అందరు స్వామి అమ్మవారికి ప్రార్థన చేసుకోండి. అలమేలమంగ వరద గోవిందాకు ఒక గంట సేపు అమ్మవారి యొక్క కళ్యాణోత్సవ కైంకర్యం జరపబడుతుంది. మీరందరూ భక్తి శ్రద్ధలతో లౌకికమైనటువంటి విషయాలను పక్కన పెట్టి భగవత్పైన భగవంతుడిపైన ధ్యానం పెట్టి మీ యొక్క కోరికలను లోకక్షేమాన్ని కాంక్షిస్తూ అమ్మవారి సేవలో పాల్గొనండి. నమో వెంకటేశాయ. భగవతో బలేన భగవతో వి
జాతమేద పవిత్రవద్ పవిత్రేణ్వాణోయే పవిత్రమర్చి అగ్నే విదమంతరా బ్రహ్మదేన పునీమహే ఉభాభ్యా పవిత్రేణ సవేన ఇదం బ్రహ్మ పునీమహే వైశ్వదేవీ పునతి దేవ్యాగాదే వక్వే సనవ వేదవృష్టాయమేమాపునత దివ్యంగసేన దివ్యేన బ్రహ్మణ ఇదం బ్రహ్మ పునీమహే ప్రభావమానేరధ్యేతి సబోధమశ్నాతి సదితం మాతరిష్వన పావమానేరధ్యేతి బ్రాహ్మణే సమృతకం హితం పావమానేర్దిశంతులోకమం కామాన్ సమర్థయంతులమాభృత బ్రాహ్మణే సమర్థకం హితం తేన దేవా పవిత్రేణ ఆత్మానం పునతే సదా తేన సహస్రధారేణ పవమాన్య పునంతు మా రాజాపత్యం పవిత్రం సదాద్యామకం హిరణ్వయం తేన బ్రహ్మ విదో వయం బోధం బ్రహ్మ పునీమహే ఇంద్రస్వనీతి సోమాపునాదో సోమస్వస్యావరుణ సమీచ్యమరాజా ప్రభృణాభి పునాదు మా స్తిరస్సున స్వస్తిర్మానుషేభ్యోర్ధ్వన్విగాదుభేదజన్మాస్తుద్విపదే సంచతుష్పదే ఓం శాంతి శాంతి శాంతి. కృష్ణగ్రీవమితి కృష్ణగ్రీవం ఏతి లభేత సౌమ్యం పభ్రం జోగామయావీతి జోగ ఆమయావీ అగ్నిం వై ఏతస్య శరీరం గచ్చతి సోమం రసః యస్య జోగ ఆమయతి అగ్నేః శరీరం నిష్క్రీణాది క్రీణాది సోమాత్ రసం ఉత యది ఇత సురిదిత భవతి జీవతి ఏవ సౌమ్యం బభ్రం ఏతి లభేత ఆగ్నేయం కృష్ణగ్రీవమితి కృష్ణగ్రీవం ప్రజాగామైతి ప్రజాగామ సోమ వై రేతో ఇది రేత
अग्नेः प्रजानामिति प्राजानाम् प्रजनयितेति प्राजनयिता सोमः एव अस्मै धीरतः दधाति प्रजामिति प्राजाम् प्रेति जनयति विन्दते प्रजामिति प्राजाम् आग्नेयम् कृष्णग्रीवमिति कृष्ण चेति लभेत सौम्यम् बभ्रम् यः ब्राह्मणः विद्याम् अनोच्चेत्यनो उच्यन विरोचेतेति विरोचेत यत् आग्नेयः भवति तेजः एव अस्मिन्नेतेन दधाति यत् सौम्यः ब्रह्म वर्चसं तेन कृष्णग्रीव इति कृष्णग्रीवः आग्नेयः भवति एव अस्मात् अवेदयन्ति स्वेदः अस्मिन्ने दधाति बभ्रः सौम्यः भवति ब्रह्मवर्चसमिति ब्रह्मवर्चसम् एव अस्मिन्ने त्रिशिं दधाति आग्नेयम् कृष्णग्रीवमिति लभेत सौम्यम् बभ्रम् आग्नेयम् कृष्णग्रीवमिति कृष्णग्रीवम् क्रोधायामिति पुरः धायाम् कर्धमानः आग्नेयः वै ब्राह्मणः अभितः सौम्यम् आग्नेयौ भवतः एव ब्रह्मणा उभयतः राष्ट्रम् परिगे गृह्णाति एकधेत्येकधा समावृन्त इति सम् आवृन्ते पुरः एनम् दधते देवासुरा इति देव असुराः येषु लोकेषु सा तं स्वायै देवतायै एते अलभत ततः वै सः मान् लोकान् अभेदे अजयत् वैष्णवम् वामनम् एति लभेत स्वर्धमानः विष्णुः एव भूत्वा इमान् लोकान् अभेदे जयति विषम इति वि एति लभेत विषमा इति वि समाः इव हि इमे लोकाः समृद्ध्या इति समृद्धैः इन्द्राय मन्युमद इति मन्यो मते मनस्वते ललामम् प्रासृङ्गम् एति सङ्ग्राम इति सङ्ग्रामे संयत्त इति संयत्ते इन्द्रियेण वै मन्युना मनसा सङ्ग्रामम् जयति इन्द्रम् एव मन्युमन्तमिति मन्यो मन्तम् मनस्वन्तम् स्वेन भागधेयेनेति भागधेयेन वेति धावति सः एव अस्मिन्ने इन्द्रियम् मन्यम् मनः दधाति जयति तम् सङ्ग्राममिति सङ्ग्रामम् इन्द्राय मरुत्वते वृष्णिसख्यमिति वृष्णिसख्यम् ग्रामकाम इति ग्रामकामः इन्द्रम् एव मरुत्वन्तम् स्वेन भागधेयेनेति धेयेन वेति धावति सः एव अस्मै सजातानिति सजातान् प्रेति यच्छति ग्रामे एव भवति यद् ऋषभः तेन यत् वृष्णिः तेन मारुतः समृद्ध्या इति समृद्धैः पश्चात् वृष्णिसख्य इति वृष्णिसख्यः पश्चादन्ववसायिनीमिति पश्चात् अन्ववसायिनीम् एव विषम् करोति सौम्यम् बभ्रम् एति लभेत अन्नकाम इत्यन्नकामः सौम्यम् वै अन्नम् सोमम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति एव अस्मै अन्नम् प्रेति यच्छति अन्नादैत्यन्नादः एव भवति बभ्रुः भवति एतत् वै अन्नस्य रूपम् समृद्ध्या इति समृद्धैः सौम्यम् बभ्रम् एति लभेत यम् अलम् राज्याय सन्तम् राज्यम् न मेदे सौम्यम् वै राज्यम् सोमम् एव स्वेन भागधेयेनेति भागधेयेन
धावति सह एव अस्मै राज्यं प्रति यच्छति उपेति एनम् राज्यं नमति बभ्रः भवति एतत् वै सोमस्य रूपम् समृद्ध्या इति संरुद्धये इन्द्राय वृत्रतुर इति वृत्रतुरे ललामम् प्रासृङ्गम् एते लभेत गता श्रीरिति गता श्रीः प्रतिष्ठा राम इति प्रतिष्ठा महापाप्मानम् एव वृत्रम् प्रतिष्ठामिति प्रतिष्ठां गच्छति इन्द्राय अभिमाति न इत्यभिमाति मे ललामम् प्रासृङ्गम् एते लभेत यः पाप्मना गृहीतः स्यात् पाप्मा वै अभिमातिरित्यभि इन्द्रम् एव अभिमाति हनमित्यभिमाति हनम् स्वेन भगधेयेन उपेति धावति सः एव अस्मात् पाप्मानम् अभिमातिम् प्रेति नुदते इन्द्राय वज्रिणे ललामम् प्रासृङ्गम् यदि लभेतायम् अलम् राज्याय सन्तम् राज्यम् न वनमेदित्युप नमेत् इन्द्रम् एव वज्रिणम् स्वेन भागधेयेनेति भाग हेयेन उपेति धावति सः एव अस्मै प्रेति यच्छति सः एनम् वज्रः भूत्यै इन्द्रे उपेति एनम् राज्यं नमति ललामः प्रासृङ्गः भवति एतद् वै वज्रस्य रूपम् समृद्ध्या इति संरुद्धै असौ आदित्यः वीति अरोचत तस्मै देवाः प्रायश्चित्तेम ऐच्छन् तस्मै एताम् ऋषभामेति अलभन्त रजम् अदधोः यः ब्रह्मवर्चस कामैते ब्रह्मवर्चस कामः स्यात् तस्मै एताम् दशऋषभामिति दशऋषभामेति लभेत अमुम् एव आदित्यम् स्वेन भागधेयेनेति भागधेयेन उपेति सः एव अस्मिन् ब्रह्मवर्चसमिति ब्रह्मवर्चसं दधाति ब्रह्मवर्चसीति ब्रह्मवर्चसि एव भवति प्रातः त्रीन् ललामान् इति लभेत ग्रीष्मे मध्यन्दिने त्रीन् सिधिपृष्ठानिति सिधिपृष्ठान् शरदि अपराह्नैत्यपर अह्नेत्रीन् श्रीवारानिति सिधिवारान् त्रीणि वै आदित्यस्य वसन्ता प्रातः ग्रीष्मे मध्यन्दिने शरदि अपराह्नैत्यपर अह्ने यावन्ति एव तेजागुंसितानि रुन्धे त्रयस्त्रय इति त्रयः त्रयः इति लभ्यन्ते अभिपूर्वमित्यभिपूर्व एव अस्मिन् तेजः दधाति संवत्सरमिति संवत्सरं पर्यालभ्यन्त इति परि आलभ्यन्ते संवत्सर इति संवत्सरः वै ब्रह्मवर्चसस्येति ब्रह्मवर्चसस्य प्रदातेति प्रदाता संवत्सर इति संवत्सरः एव अस्मै ब्रह्मवर्चसमिति ब्रह्मवर्चसं प्रेति यच्छति ब्रह्मवर्चसेति ब्रह्मवर्चसे एव भवति संवत्सरस्येति संवत्सरस्य परस्तात् प्राजापत्यमिति प्राजा कद्रौ येति लभेत प्रजापतिरिति प्रजापतिः सर्वाः देवताः देवतासु एव विभीयाद् दुश्चर्मेति दुःचर्मा भविष्यामि इति सोमा पौष्णमिति सोमा पौष्णं श्यामं येति लभेत सौम्यः वै देवतया पुरुषः पशवः स्वया एव अस्मै देवतया पशुभिरिति पशुभिः त्वचं करोति न दुश्चर्मेति दुः भवति देवाः च वै यमः च अस्मिन् अस्पर्धन्त सः यमः देवानाम् इन्द्रियं वीर्यम् अयुवत तत् यमस्य
देवाः अमन्यन्ता यमः वै इदम् अभूत् यद् वयं स्मः इति प्रजापतिम् उपेति स्वायतौ प्रजापतिरिति प्रजापतिः आत्मनः उक्षवसावित्युक्षवसौ निरिति अमिता ते देवाः वैष्णवरुणीमिति वैष्णा वरुणीं वसाम एते अलभन्त ऐन्द्रम् उक्षाणम् वरुणेन एव विष्णुना यज्ञेन प्रेति अनुदन्त ऐन्द्रेण एव अस्य इन्द्रियम् अवृञ्जत यः भ्रातृव्यवानिति भ्रातृव्यवान् स्यात् सः स्पर्धमानः वैष्णवरुणीमिति वैष्णवरुणीं वसाम एते उक्षाणम् वरुणेन एव भ्रातृव्यम् ग्राहयित्वा विष्णुना यज्ञेन प्रेति ऐन्द्रेण एव अस्य इन्द्रियम् वृन्ते भवति आत्मना आपरेति अस्य भ्रातृव्यः भवति इन्द्रः वृत्रम् अहन्नेतम् वृत्रः हतः षोडशभिरिति षोडशभिः भोगैः असिनात् तस्य वृत्रस्य श्रीरसतः गावः उदिति आयन्नताः वैदेह्यः अभवन् दासामृषभः जघने अनो उदिति ऐते तम् इन्द्रः जायत सः अमन्यतायः वै इम आलभेतेत्या आलभेदमुच्येत अस्मात् सः आग्नेयम् कृष्णग्रीवमिति कृष्णग्रीवम् एति अलभत ऐन्द्रम् भवम् तस्य अग्निः एव स्वेन भागधेयेनेति भागधेयेन उपसृत इत्युपसृतः षोडशधा वृत्रस्य भोगान् अपीति अदहत् ऐन्द्रेण इन्द्रियम् आत्मन् अधत्त यः पाप्मना गृहीतः स्यात् सः आग्नेयम् कृष्णग्रीवमिति कृष्णग्रीवम् एति लभेत ऐन्द्रम् ऋषभम् अग्निः एव अस्य स्वेन भागधेयेनेति भागधेयेन उपसृत इत्युपसृतः आत्मानम् अपीति ऐन्द्रेण इन्द्रियम् आत्मन् धत्ते मुच्यते पाप्मनः भवति एव ज्यावा पृथिव्याम् धेनौ एति ज्योगपरुद्ध इति ज्योग अपरुद्धः अनयोः अप्रतिष्ठित इत्यप्रतिष्ठितः अथ एषः ज्योग अपरुद्ध इत्यपरुद्धः पृथिवी इति द्यावा पृथिवी एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति ते इति एव एनम् प्रतिष्ठामिति प्रतिष्ठाम् गमयतः प्रतीति एव तिष्ठति पर्यारिणी परिहारी इव हि एतस्य राष्ट्रम् यः ज्योगवरुद्ध इति ज्योग अवरुद्धः समृद्ध्या इति समृद्ध्यैः वायव्यम् वत्सम् एति लभेत वायुः वै अनयोः वत्सः वै एतस्मै लोकाः अपशुष्का इत्यपशुष्काः विट् अपशुष्के त्यप शुष्का अथ एषः ज्योग अवरुद्ध इत्यप रुद्धः वायुम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव विषम् प्रेति धावयति प्रेति अस्मै इमे लोकाः स्नुवन्ति विट् उपेति तिष्ठते इन्द्रः बलस्य बिलम् अपेति और्णोत् सः यः उत्तम इत्युदमः पशुः आसीत् तम् पृष्ठम् प्रदेति सङ्गृह्येति सङ्गृह्य उदिति अक्षितत् तम् सहस्रम् बसवः अनु उदिति आयन् सः उन्नत इत्युत नतः अभवत् यः पशुकाम इति पशुकामः स्यात् सः एतम् ऐन्द्रम् उन्नतमित्युत नतम्
इति लभेत इन्द्रो एव स्वेन भागधेयेन इति भागधेयेन उपेति सः एव अस्मै पशून् प्रेति यच्छति पशुमान् इति पशुमान् एव भवति उन्नत इत्युतोन्नतः लक्ष्मी यत् उन्नत इत्युतोन्नतः लक्ष्म्या एव पशून् अवेति रुन्धे यदा सहस्रं वशून् प्राप्नुयादिति प्राप्नुयात् अथ वैष्णवं वामनं यदि लभेत एतस्मिन् वै तत् सहस्रम् अधीते तस्मात् एषः वामनः समीषित इति साम् ईषितः पशुभ्य इति पशुभ्यः एव प्रजातेभ्य इति प्रजातेभ्यः तिष्ठामिति प्रति सां दधाति कः अर्हति सहस्रं पशून् प्राप्तुमिति प्राप्तुम् इति अहोरात्राणीत्यः रात्राणि एव सम्पाद्येति सम्पाद्य इति लभेत बसवः वै अहोरात्राणीत्य रात्राणि वशून् एव निधि प्रजातान् प्रतिष्ठामिति प्रदेशां गमयति ओषधेभ्य इत्योषधेभ्यः वेहतौ इति लभेत प्रजाकाम इति प्रजाकामः ओषधयः वै एतम् प्रजाया इति प्रजायै परिति यः अलं प्रजाया इति प्रजायै सल्न प्रजामिति प्रजाम्न ओषधया खलु वै एतस्यै सोदम् अपि घ्नन्ति या वेहत् ओषधीः एव स्वेन भागधेयेनेति भागधेयेन उपेति ताः एव अस्मै स्वात् योनेः प्रजामिति प्रजां प्रेति जनयन्ति विन्दते
राजाम आपः वै ओषधयः पुरुषः आपः एव अस्मै असतः सत् ददति तस्मात् आहोयः च एवं वेदायः च न आपः तु वा असतः सत् ददति इति ऐन्द्रीं सुतवसामिति सुत एति लभेत भूतिकाम इति भूतिकामः अजातः वै एषः यः अलं भोचि सन् भूतिं न आप्नोति प्रा आप्नोति इन्द्रं खलु वै एषा सुत्वा वसा अभवत् इन्द्रम् एव स्वेन भागधेयेन भागधेयेन वेति धावति सः एव एनं भूतिम् गमयति भवति एव यं सुत्वा वसा स्यात् तम् ऐन्द्रम् एव लभेत एतत् वा तत् इन्द्रियं साक्षादिति साक्षात् एव इन्द्रियम् अभेति रुन्धेः ऐन्द्राग्नमित्यैन्द्र अग्नम् पुनरत्सृष्टमिति सृष्टम् येति लभेतायः येति तृतीया आते पुरुषात् सोमं हूनाभिभेदे विच्छिन्न इति विच्छिन्नः वै एतस्य सोमपीठ इति सोमापीठः यः ब्राह्मणः सन् येति तृतीया आत् पुरुषात् सोमं हूनाभिभेदे इति इन्द्र अग्नि एव सेन भागधेयेनेति भागधेयेन वेति धावति तौ एव अस्मै सोमपीठमिति सोमापीठं प्रेति यच्छतः उपेति एनं सोमपीठ इति सोमापीठः नमदीयते ऐन्द्रः भवति इन्द्रियं वै सोमपीठ इति सोमापीठः इन्द्रियम् एव सोमपीठमिति सोमापीठम् अवेति रुन्धेः आग्नेयः भवति आग्नेयः वै ब्राह्मणः स्वाम् एव देवता समिति तनोति पुनरुत्सृष्ट इति पुनः उत्सृष्टः भवति पुनरुत्सृष्ट इति पुनः उत्सृष्टः इव हि हेतस्य सोमपीठ इति सोमापीठः समृद्ध्या इति सा वृद्धये ब्राह्मणस्पत्यमिति ब्राह्मणः पत्यं तु परं येति लभेत चरन्नित्यभिचरन् ब्रह्मणः पतिम् एव सेन भागधेयेनेति भागधेयेन उपेति धावति तस्मै एव येति मृच्छति तजग आत्म येति रक्षति तु परः भवति क्षुरभवति क्षुरभवैः वै येषा लक्ष्मी यत् तु परः समृद्ध्या इति समृद्धैः स्वः योगः भवति वज्रः वै स्वः वज्रम् एव अस्मैः प्रेरिहरति सरमयमिति सरामयम् बर्हिः ददाति एव एनम् वै भेदगः युद्धः भिनत्ति एव एनम् बार्हस्वत्यं श्रुतिपृष्ठमिति श्रुतिपृष्ठ एते लभेत रामकामैति ग्रामकामः यः कामयेत पृष्ठं समानानाम् इति बृहस्पतिः एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव एनं पृष्ठं समानानाम् करोति ग्रामी एव भवति श्रीपृष्ठ इति श्रीपृष्ठः भवति स्वत्यः हि एषः देवतया ध्यैवोष्णं श्यामं येति लभेत अन्नकाम इत्यन्नकामः अन्नं वै पूषा पूषणम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव अस्मै अन्नम् उपेति यच्छति अन्नाद इत्यन्नादः एव भवति श्यामः भवति एतद् वै अन्नस्य रूपं समृद्ध्या इति सारुद्धये मारुतं वृष्ण्यं येति लभेत अन्नकाम इत्यन्नकामः अन्नं वै मरुतः मरुतः एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति ते एव अस्मै अन्नं वेति यच्छन्ति अन्नाद इत्यन्नादः एव भवति वृष्णिः भवति एतद् वै अन्नस्य रूपं समृद्ध्या ऐन्द्रम्
अरुणं येति लभेता इन्द्रियकामहितेन्द्रिया कामः इन्द्रं एवेन भागधे येनेति भागधेयेन वेति धावति सः एव अस्मिन् इन्द्रियं दधाति इन्द्रियावि एव भवति अरुणः भ्रूमाणिति भ्रूमाणे भवति एतदेवै इन्द्रस्यारूपं समृद्ध्या सावित्रम् उपध्वस्तमित्युपध्वस्तम् येति लभेत शनिगा महिति शनिगा महासविता वै प्रसवानामिति प्रसवानाम् ईशे सवितारम् एव स्वेन कथे चेतेति भागधे चेत उपेति धावति सः एव अस्मै शनैं प्रेति सुवति दानगामा इति दानगामाः अस्मै प्रजा इति प्राजाः भवन्ति उपध्वस्त इत्युपध्वसः भवति सावित्रः हि एषः देवतया समृद्ध्या इति समृद्ध्यैः वैश्वदेवमिति वैश्वदेवम् महोरूपमिति महोरूपम् एति लभेत अन्नगाम इत्यन्नगामः स्वदेवमिति वै स्वदेव वै अन्नौ विश्वान् एव देवान् स्वेन भागधेयेनेति भागधेयेन उवेति धावति ते एव अस्मै अन्नौ प्रेति यच्छन्ति अन्नाद इत्यन्नादः एव भवति बहुरूप इति बहुरूपः भवति बहुरूपमिति बहुरूपं हि अन्नं समृद्ध्या इति समृद्धैः वैश्वदेवमिति वैश्वदेवम् बहुरूपमिति बहुरूपम् इति लभेत ग्रामगाम इति ग्रामगामः वैश्वदेवा इति वैश्वदेवाः वै सजाता इति सजाताः विश्वान् एव देवान् स्वेन भागधे एतेति भागधेन उपेति धावति स एव अस्मै सजातानि सजातान् प्रेति यच्छन्ति एव भवति बहुरूप वैति बहुरूपः भवति बहुदेवत्य इति बहुदेवत्यः हि एषः समृद्ध्या इति समृद्धैः प्राजापत्यमिति प्राजापत्यम् उपरं यति लभेत यस्य अनाज्ञातमित्यनाज्ञातम् इवाज्योग आमये प्राजापत्यैरि प्राजापत्यः वै पुरुषः प्रजापतिरिति प्रजापतिः खलु वै तस्य वेद यस्य अनाज्ञातमित्यनाज्ञातम् इवाज्योग आमयति प्रजापतिमिति प्रजापतिः एव स्वेन भागधे एतेति भागधेयेन उवेति धावति सः एव एनम् तस्मात् सामात् मुञ्चति तु परः भवति प्राजापत्यैति प्राजापत्यः हि एषः देवतया समृद्ध्या इति वषट्कार इति वषटेकारः वै गायत्र्यै शिरः अच्छिनते तस्यैरसः परेति अवदते तम् बृहस्पतिः उपेति अगृह्णाति सा श्रीपृष्ठेति श्रीपृष्ठा वसा अभवत् द्वितीयं परा वदति परा अवदते तं मित्रावरुणा विधि मित्रावरुणौ उपेति अगृह्णा द्विरूपेति द्विरूपा वसा अभवत् यः तृतीयः परापदति परा अवदते तं विश्वे देवाः वेति अगृह्णन् सा बहुरूपेति बहुरूपा वसा अभवत् यः चतुर्थः परापदति परा अपदते सः पृथिवीं प्रेति अविदते तं बृहस्पतिः अभीति अगृह्णात् अस्तु एव अयं भोगाय इति सः वृक्षवस इत्युक्षवसः समिति अभवत् लोहितम् परापतदिति परा अपतते रुद्रः उपेति अगृह्णात्
रौद्री रोहिणी वसा अभवत बृहस्पत्या श्रीपृष्ठामिति श्रीपृष्ठामेति रभेत ब्रह्मवर्चसामहि ब्रह्मवर्चसा कामहाबृहस्पतिमेव स्वेन भागधेयेनेति भागधेयेन वेति धावति सः एव अस्मिन् ब्रह्मवर्चसमिति ब्रह्मवर्चसौ तदाति ब्रह्मवर्चसीति ब्रह्मवर्चसी एव भवति छन्दसा वै एषः रसः यत् वसारसः इव खलु वै ब्रह्मवर्चसमिति ब्रह्मवर्चसौ छन्दसाम् एव रसेनारसौ ब्रह्मवर्चसमिति ब्रह्मवर्चसौ अवेति रुन्धे मैत्रा वरुणीमिति मैत्रा वरुणी द्विरूपामिति द्विरूपा एति लभेत वृष्टिकामयिति वृष्टिकामः मैत्रौ वै आह वारुणी रात्रिः अहोरात्राभ्यामित्याह रात्राभ्यां खलु वै पर्जन्या वर्षति मित्रावरुणामिति मित्रावरुणो एव सेना भागधे एनेति भागधे न वेति धावति तौ एव अस्मै अहोरात्राभ्यामित्याह रात्राभ्याम् पद्यन्यो वर्षयतः छन्दसां वै एषः रसः यद् वसारसः इव खलु वै वृष्टिः छन्दसाम् एव रसेनारसं वृष्टिम् अवेति रुन्धेः मैत्रा वरुणीमिति मैत्रा वरुणी खलु वै प्रजयति प्राजा छन्दसाम् एव रसेनारसं प्रजामिति प्राजा भवेति रुन्धे वैश्वदेवीमिति वैश्वदेवीं बहुरूपामिति बहुरूपा एति लभेत अन्नगामयित्यन्नगामः वैश्वदेवमिति वैश्वदेवम् वै अन्नम् विश्वाने एव देवाने स्वेन भागधेयेनेति भागधेयेन उपेति धावति ते एव अस्मै अन्नम् उपेति यच्छन्ति अन्नादैत्यन्न अरः एव भवति छन्दसां वै एषः रसः यदेवसारसः इव खलु वै अन्नम् छन्दसा एव रसेनारसौ अन्नम् अवेति रुन्धे वैश्वदेवीमिति वैश्वदेवी बहुरूपामिति बहुरूपाम् एति लभेत ग्रामगामयिति ग्रामगामः वैश्वदेवा इति वैश्वदेवाः वै सजाता इति सजाताः विश्वान् एव देवान् स्वेन भागधेयेनेति भागधेयेन उपेति धावति ते एव अस्मै सजातानिति सजातान् यच्छन्ति ग्रामे एव भवति छन्दसां वै एषः रसः यद् वसारसः इव खलु वै सजाता इति सजाताः छन्दसाम् एव रसेनारसौ सजातान् अवेति रुन्धे वृक्षवसमित्युक्षवस एते लभेत ब्रह्मवर्चसामहिति ब्रह्मवर्चसा कामः बृहस्पतिमो एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सा एव अस्मिन् ब्रह्मवर्चसमिति ब्रह्मवर्चस श्रेयो वसीयः यत्सम्भूतम् भूतम् ज्योतिष्माग्रस्तेजस्वानादवद्भिस्तवन्नभितवन्न कल्याणाः।
Ha ha ha.
विधाति ब्रह्मवर्चसि इति ब्रह्मवर्चसि एव भवति वसौ वै एषः चरति यद् वृक्षा वसः इव खलु वै ब्रह्मवर्चसमिति ब्रह्मवर्चसं वसेन एव वसं ब्रह्मवर्चसमिति ब्रह्मवर्चसम् अवेति रुन्धेः रौद्रीं रोहिणीं येति लभेताभिजरन्नित्यभिजरन्ने रुद्राम् एव सेन भागधे येनेति भागधेन इति धावति तस्मैः एव येनम् येति पृच्छति ताजग आत्यो येति पृच्छति रोहिणी भवति रौद्रीः एषा देवतया समृद्ध्या इति संवृद्धिः स्व्यः योगः भवति वज्रः वै स्व्यः वज्रम् एव अस्मै प्रेति हरति सर्वयमिति सर्वयम् बलिः शृणाति एव येनम् वैभीतकः इत्महाभिनत्ति एव येनम् असौ आदित्यः नावीति अरोचतारस्मैः एवाः प्रायश्चिद्यम् ऐच्छन्ने तस्मैः एतां सौरीं श्वेतां वसाम् येति अलभन्ततया एव अस्मिन्ने ऋतोयः ब्रह्मवक्षसामिति ब्रह्मवक्षस महास्यादेतस्मैः एतां शौरीं श्वेतां वसाम् एति लभेता अमुम् एव आदित्यं श्वेन भागधेयेनेति भागाधेयेन उपेति धावति सः एव अस्मिन्ने ब्रह्मवक्षसमिति ब्रह्मवक्षसं दधाति ब्रह्मवक्षसेति ब्रह्मवक्षसे एव भवति वैलवः योपः भवति असौ वै आदित्यः यतः अजायता ततः निर्वः उदिति अधिष्ठते स योनिति स योनि एव ब्रह्मवक्षसमिति ब्रह्मवक्षसम् अवेति रुन्धेः ब्राह्मणस्पत्यामिति ब्राह्मणः पत्याम् बभ्रुकर्णीमिति बभ्रुकर्णीं येति लभेत अभिचरन्नित्यभिचरन्ने वारुणं दशकपालमिति दशाकपालम् पुरस्ताः तेनेति लपेते वरुणेन एव भ्रातृव्यं गाहयित्वा ब्रह्मणा श्रुतेः बभ्रुकर्णीति बभ्रुकर्णी भवति यदेवै ब्रह्मणः रूपं समृद्ध्या इति संवृद्धेः स्याः रूपः भवति वज्रः वै स्यः वज्रः एव अस्मै प्रेति हरति शरमयमिति शरमयम् बलिः शृणाति एव येनम् वैभीतः इत्महाभिनत्ति एव येनम् वैष्णव वामनम् येति लभेतायं यज्ञः न उपगमेदित्युपगमे एते विष्णो वै यज्ञः विष्णो एव भागधेयेनेति भागधेयेन उपेति धावति सः एव अस्मै यज्ञं वेति यच्छति उपेति येनम् यज्ञः मदे वामनः भवति वैष्णवः हि एषः देवतया समृद्ध्या इति समृद्धिः त्वाष्ट्वा पडवं येति लभेत पशुकामहिति पशुकामः त्वष्टाः वै पशूनां मिथुनानां प्रजनयितेति प्रजनयिता त्वष्टारम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव अस्मै पशूने मिथुनाने प्रेति जनयति प्रजेति प्राजाहि वै एतस्मिन्ने प्रविष्टा इति प्राविष्टाः अथ एषः पुमान् सन् बलवः साक्षात् साक्षात् एव प्रजामिति प्राजां पशून् अवेति रुन्धेः मैत्रम् श्वेतां येति लभेत पशुकामिति पशुकामः ग्रामैति सङ्ग्रामे संयत्नगिति संयत्तेः समयकामैति समयकामः मित्रम् एव स्वेन भागधेयेनेति भाग धेयेन उपेति धावति सः एव येनम् मित्रेण समिति नयति यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्या प्राणाः प्राणादीक्षा प्राणिरेव प्राणान् दीक्षामरुन्धे ॐ
ओन्नाहुतिमुक्तवाञ्जहोति सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् स्वाहा विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा।